மனசுலோ சங்கல்பிంచండి. பக்தர்கள் எல்லாருமே உங்களுடைய கோத்திரம் நாமதேய நட்சத்திரம் குடும்பத்தில் எல்லாரோடைய நாமதேய நட்சத்திரம் మనసులియే సంకల్పత பண்ணுங்கோ. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం రాని వారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. సంకల్ప విధానం தெரிஞ்சவா సంకల్పత பண்ணுங்கோ. సంకల్ప విధానం தெரியாதவா தாயாரையும் பெருமாளையும் ప్రార్థన பண்ணுங்கோ. सर्वेषां भक्तजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवाञ्छता फलसिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंद. ఓం నమో హేమ పద్మాసనాసీనాయై నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ విశ్వావసునామ సంవత్సరం దక్షిణాయనం హేమంత ఋతువు పుష్యమాసంలో కృష్ణపక్షం జరుగుతూ ఉండగా పంచమీ తిథి పూర్వకంగా మఖా నక్షత్రయుక్తమైనటువంటి చక్కని బుధవారం నాడు అదిగో మాతృమూర్తి అందమైనటువంటి శ్రేష్టమైన స్వర్ణ పద్మంలో కుదురుగా కూర్చున్నటువంటి ఆ హృదయ నాయికగా భాసించేటువంటి వైకుంఠనాథుని యొక్క పట్టపురాణి జగన్మాత మాతృమూర్తి శ్రీమతి పద్మావతి తమ యొక్క దివ్యమైనటువంటి తిరుచుకనూరు క్షేత్రం నుంచి మంత్రమాహేశ్వరిగా శ్రేష్టమైనటువంటి మంత్రమయిగా మంత్రస్వరూపంతో ప్రత్యక్షమై స్వామివారి హృదయం నుంచి ఆవిర్భవించినటువంటి ఆ దివ్యమూర్తి అదిగో సమస్త ప్రాణులకు సుఖాన్ని కలిగిస్తూ భక్త సంకల్పపూర్వకంగా తమ యొక్క నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని ఆ స్వామివారి యొక్క సన్నిధానంలో స్వామివారి యొక్క దివ్యమైనటువంటి ఆ చిరునవ్వుల ప్రవాహంలో విశ్వానికి శాంతి కలిగించేటట్లుగా తాను చక్కగా తన యొక్క అనుగ్రహంతో ఇక్కడ అమ్మవారు నిత్య తిరు కళ్యాణాన్ని స్వీకరిస్తున్నటువంటి దివ్య క్షణాలు. మా వందే లక్ష్మీం పరమశివమయీం శుద్ధజాంబూనదాభాం తేజోరూపాం కనకవసనాం సర్వభూషోజ్వలాంగీం బీజాపూరం కనకకలశం హేమపద్మం దధానాం ఆద్యాం శక్తిం సకలజననీం విష్ణువామాంక సంస్థాం. అత్యద్భుతమైన రీతితో అందమైనటువంటి స్వర్ణ సింహాసనం మీద ఈ చక్కని పుష్యమాసంలో శ్రేష్టమైనటువంటి సంక్రాంతి దివ్య ఉత్సవాలను దగ్గరగా వచ్చేటువంటి ఈ శుభ సందర్భంలో స్వయంగా గోదాదేవి మాతృమూర్తిగా అందమైన చిలుకలు రెండు
శ్రేష్టమైనటువంటి అమ్మవారి యొక్క అద్భుతమైనటువంటి ఆ గజపుష్పమాల మీద వాలి చక్కగా అమ్మవారికి హంగు చేస్తూ శ్రేష్టమైనటువంటి ఆమె యొక్క దివ్యమూర్తికి ఆనందాన్ని కలిగిస్తున్నటువంటివై ప్రకాశిస్తుండగా మాతృమూర్తి అదిగో పరిమళభరితమైన తిరుకల్యాణ మండపంలో పాంచరాత్ర ఆగమ విధానంలో కళ్యాణం స్వీకరిస్తూ ఆశీర్వదిస్తున్నారు. పద్మావతీ రమణ గోవింద గోవింద. तया मदन्तस्तधमाज्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनादो पादप्राणेने शिरोमयो भोः या वा पृथिवी वयसापयोभिः कृतावरे यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतकं रसं सर्वगं सबोधमश्नाति सदिदं मातरिश्वना पावमानीर्य अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्त्ययनीः सुदुघाहि वयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं तेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सुतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सह मा पुनातो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः. अभेदे अस्ताद् विश्वाः वदनाः राधेः तद् अग्निः आह तद् वो सोमः आह बृहस्पतिः सविता तद् मे आह पूषा अधात् सुकृतस्येति सुकृतस्य लोके यद् अक्रन्दः प्रथमं जायमानः उद्यन्नित्यतो यन् समुद्रः उत वा पुरीषात् सेनस्य वक्षा हरिणस्य बाहो इति उपस्तुतमित्युपस्तुतं जनिमा तत् ते अर्वन् अपां पृष्ठम् असि योनिः अग्नेः समुद्रम् अभितः पिन्वमानं वर्धमानं महः येति च पुष्करं
दिवः मात्रया वरिणा प्रथस्व ब्रह्मजज्ञानं प्रथमं पुरस्ताद् वीति श्रीमतः सुरुच इति सुरुचः वेनः आवहासः बुद्धिया आह उपमा इत्युपमाः अस्य विष्ठा इति वित्साः सतः च योनिम् असतः च विवः हिरण्यगर्भ इति हिरण्यगर्भः समिति अवर्तत अग्रे भूतस्य जातः पतिः एकः आसीत् सः दाधार पृथिवीं द्याम् उत इमां कस्मै देवाय अभिषा विधेम द्रप्सः जस्कन्द पृथिवीम् अन्विति द्याम् इमं च योनिम् अन्विति यः च पूर्वः तृतीयं योनिम् अन्विति सञ्चरन्तमिति संचरन्तम् द्रप्सं जुहोमि अन्विति सप्त होत्राः नमः अस्तु सर्पेभ्यः ते के च पृथिवीम् अनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यः नमः ये अधः रोचने दिवः ये वा सूर्यस्य रश्मिषु येषाम् अप्सित्यपसु सदः कृतं तेभ्यः सर्पेभ्यः नमः याः ऋषवः यातु धानानामिति यातु धानानां ये वा वनस्पतीन् अनु एव अवटेषु सेरदे तेभ्यः सर्पेभ्यः नमः ध्रुवा असि धरुणा अस्तृता विश्वकर्मणेति विश्वकर्मणा सुकृतेति सुकृता मा त्वा समुद्रः उदिति वधीत् मा सुपर्ण इति सुपर्णः अव्यथमाना पृथिवीं दृगम्हा प्रजापतिरिति प्रजापतिः त्वा साधयतु पृथिव्याः पृष्ठे यजस्वतीं प्रथस्वतीं रथः असि पृथिवी असि भूः असि भूमिः असि अदितिः असि विश्वधाया इति विश्वधायाः विश्वस्य भुवनस्य धर्त्री पृथिवीं यच्छा पृथिवीं दृगम्हा पृथिवीं मा हिगंसीः विश्वस्मै प्राणायेति प्राणाय वानायेत्यपानाय व्यानायेति वि अनाय उदानायेत्युतो अनाय प्रतिष्ठाय इति प्रतिष्ठायै चरित्राय अग्निः त्वा अभीति पातो मह्या स्वस्त्या छद्दिशा सन्तमेनेति सन्तमेन दया देवदया अंगिरस्वत् ध्रुवा सीता काण्डात् काण्डादिति काण्डात् काण्डात् प्ररोहन्तीति प्ररोहन्ति परुषः परुष इति परुषः परुषः परि देवानहादोर्वे प्रेति तमो सहस्रेण सतेन च या सतेन प्रतनोषीति प्रतनोषि सहस्रेण विरोहसीति विरोहसि तस्याः ते देवी इष्टके विधेम हविषा वयम् अषाढा असि सहमाना सहस्व अराधीः सहस्व अराधीयतः सहस्व वृतनाः सहस्व वृतन्यतः सहस्रवीर्येति सहस्रवीर्या असि सा महाजुन्व मधुवादाः हृदायदैत्यर्थ यते मधुक्षरन्ति सिन्धवः माध्वीः नः सन्तु ओषधीः मधुनग्धम् उत उषसि मधुमदिति मधुमत् पार्थिवं रजः मधुद्यौः अस्तु नः पिता मधुमानिति मधुमान् नः वनस्पतिः मधुमानिति मधुमान् अस्तु सूर्यः माध्वीः गावः भवन्तु नः महीद्यौः पृथिवी च नः इमं यज्ञं मिमिक्षतां विवृतां नः भरीमभिरिति भरीमभिः तद् विष्णोः परमं पदं सदा पश्यन्ति सूरयः तद् विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवि इव चक्षुः आततमित्याततं ध्रुवा असि पृथिवी सहस्व वृतन्यतः
स्यूता देवेभिः अमृतेन येति अगाः याः ते अग्ने सूर्ये रुचः उद्यतयुज्यतो यतः दिवम् आतन्वन्ति तन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः रुचे जनाय नः कृधियाः वः देवाः सूर्ये रुचः गोषु अश्वेषु याः रुचः इन्द्र अग्नि इतीन्द्र अग्नि ताभिः सर्वाभिः रुचं नः दत्ता बृहस्पते विराटिति विराट् ज्योतिः अधारयते सम्राटिति सम्राट् ज्योतिः अधारयते स्वराटिति स्वराट् ज्योतिः अधारयत् अग्ने युक्ष्व हि ये तव अश्वासः देव साधवः अरं वहन्ति आशवः युक्ष्व हि देवहूतमानिति देवहूतमान् अश्वान् अग्ने रथेः इव नीतिहोदा पूर्व्यः सदः द्रप्सा च स्कन्धा पृथिवीम् अन्विदिद्याम् इमं च योनिम् अन्विदीयः च पूर्वः तृतीयं योनिम् अन्विदि सञ्चरन्तमिति संचरन्तं द्रप्सं जुहोमि अन्विति सप्त होत्राः अभूत् इदं विश्वस्य भुवनस्य आजिनम् अग्नेः वैश्वानरस्य च अग्निः ज्योतिषा ज्योतिष्मान् रुक्मः वर्चसा वर्चस्वान् से त्वा समिति स्रवन्ति सरितः न धेनाः अन्तः हृदा मनसा पूयमानाः हृदस्य धाराः अभीति चाकसीमि हिरण्ययः वेदसः मध्ये आसाम् तस्मिन् सुवर्णैति सुवर्णः मधुकृदिति मधुकृत् कुलायी भजन् आस्ते मधु देवताभ्यः तस्य आसते हरयः सप्त तीरे स्वधामिति स्वधां दुहानाः अमृतस्य धाराम् आदित्यं गर्भं वयसा समञ्जन्निति समञ्जन् सहस्रस्य प्रतिमामिति प्रतिमां विश्वरूपमिति विश्वरूपं परीति वृन्धि अरसा मा अभीति वृक्षः शतायुषमिति शता आयुषं नुहि तीयमानः इमं मा हिगुंसीः त्रिपादमिति त्रिपादं पशूनां सहस्राक्षेति सहस्राक्ष मेधे येति क्षीयमानः अयम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः निधि सीता पादस्य ध्राजिं वरुणस्य नाभिम् अश्वं जज्ञानं शरीरस्य मध्ये शिशं नदीनाम् हरिम् अद्रिबुद्धमित्यद्रिबुद्धम् अग्ने माहिगुंसीः परमे व्योमन्निधिवि ओमन् इमं माहिगुंसीः एकशभमित्येकशभं पशूनाम् अनिकृतं वाजिनं वाजिनेषु गौरम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीता अजस्रम् इन्दुम् अरुषं भुरण्यम् अग्निम् ईडे पूर्वचित्तामिति पूर्वचित्तौ नमो भीरिति नमः भिः सह पर्वभिरिति पर्वभिः ऋतुष इत्यर्थोषः कल्पमानः गाम् माहिगुंसीः अदितिं विराजमिति विराजम् इमं समुद्रम् शतधारमिति शतधारम् उत्सवं यच्यमानमिति अच्छमानं भुवनस्य मध्ये घृतं दुहानाम् अदितिं जनाय अग्ने माहिगुंसीः परमे व्योमन्निधिवि होमन् गवयम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीता वरोत्रिं तुष्टुः वरुणस्य नाभिम् अभिं जज्ञाना रजसः परस्माद् महीं साहस्रीं
असुरस्य माया अग्ने माहिगंसिः परमे व्योमन्निधिवि ओमन्ने इमाम् ऊर्णायं वरुणस्य मायां त्वचं पशूनां द्विपदामिति द्विपदां चतुष्पदामिति चतुःपदां तुष्टुः प्रजानामिति प्रजानां समं धनित्रम् अग्ने माहिगंसिः परमे व्योमन्निधिवि ओमन्ने उष्ट्रम् आरण्यम् अन्विदिते दिशामि तेन चिन्वानः तनुवः नीति सीदा यः अग्निः अग्नेः तपसः अधीति जातः सोजाद पृथिव्याः तपः दिवः परि येन प्रजा इति प्रजाः विश्वकर्मेति विश्वकर्मा आप्यानडिति विआनटे तम् अग्ने हेडः परीति ते प्रणक्तु अजाहि अग्नेः अजनिष्ठ गर्भाद् सा वै अपश्यत् जनितारम् अग्रे तया आरोहम् आयन् उपेति मेध्यासः तया देवाः देवताम् अग्रे आयन् सरभम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीदा इन्द्र अग्नि इति इन्द्र अग्नि ఓం నమో భగవత్యై హేమాంబుజపీఠికాయై నమో నమః. అదిగో సమస్తమైనటువంటి దేవతలు ఏ దేవదేవిని నిరంతరం కీర్తిస్తూ భావిస్తూ తమ హృదయాలలో అమ్మవారి యొక్క విశేష రూపమైనటువంటి ఆజ్ఞానుసారం విశ్వరక్షణాది విశ్వధర్మ రక్షణాది విశేషాలను పాలిస్తూ ఉన్నారు. అటువంటి దివ్యమైనటువంటి లక్ష్మీమూర్తి పరమ శివమయ స్వరూపంతో ప్రకాశిస్తూ శ్రేష్టమైనటువంటి అప్పటమైనటువంటి బంగారు స్వర్ణకాంతులు ఈనుతున్నటువంటి సమస్తమైనటువంటి సంభారాలతో అద్భుతమైనటువంటి కాంతులీనేటువంటి రత్నాల కాంతులు పొదగిన అందమైనటువంటి ఆభరణాలు ధరించి స్వయంగా తేజోరూపంగా బంగారుమయమైనటువంటి పట్టు కళ్యాణ వస్త్రాన్ని ధరించినటువంటిదై ఎవరైతే తనను ఉపాసించినటువంటి భక్తులందరికీ కూడా సమస్తమైనటువంటి కోరికలు తీరేటట్టుగా తమ అనుగ్రహాన్ని అందిస్తున్నారో అటువంటి మొట్టమొదటి శక్తి రూపంగా స్వామివారి యొక్క హృదయం నుంచి ఆవిర్భవించినటువంటి మంత్రశక్తి స్వరూపిణి దివ్య తేజోమూర్తి పద్మావతి మాతృమూర్తి తన యొక్క అద్భుతమైన స్వరూప స్వభావాదులతో స్వామి యొక్క వక్షస్థలంలో తాను చక్కగా నివాసముంటూ ఆ భగవంతుడిని చక్కగా భక్తుల విషయంలో ప్రేరేపిస్తూ ఆయన్ను చేరడానికి భక్తులందరికీ కూడా సహకరిస్తోందో అటువంటి తల్లి అద్భుతమైనటువంటి వధూ పూజను చక్కగా స్వీకరించారు. ఆ తర్వాత చక్కగా హోమాత్మకమైనటువంటి కార్య విశేషాన్ని స్వీకరించడానికి సన్నద్ధమై వేదమంత్ర విశేషాలతో ఆఘారకర్మ అనే హోమకర్మను స్వీకరిస్తున్నారు. పద్మావతీ రమణ గోవింద గోవింద. నిరజ్యంతామసవ్యస్య భూరేః సహస్రమేతి సహః తమా సహసా వాజయంతే దివాజయంతా ప్రేతి చర్షణిభ్య ఇతి చర్షణిభ్యః వర్ధనా హవేషో ప్రేతి పృథివ్యాః ऋचाथे इति दिवः च प्रेति सिन्धुभ्य इति सिन्धुभ्यः प्रेति गिरिभ्य इति गिरिभ्यः महित्वेति महित्वा प्रेति इन्द्राग्नि इति इन्द्र अग्निः विश्वा भुवना अदिति अन्या मरुतः यस्य हि क्षये पाथ दिवः
विमहस इति विमहसः सः सुगोपातमैति सुगोपातमः जनः यज्ञैः वा यज्ञवाहस इति यज्ञ वाहसः विप्रस्य वामतीनां मरुद्धा शृणुताहमं श्रियसे एकं भानुभिरिति भानुभिः समिति मिमिक्षिरे ते रश्मिभिरिति रश्मिभिः ते ऋक्वभिरित्रिक्वभिः सुखादय इति सुखादयः ते वासीमन्त इति वासीमन्तः इस्मिनः अभिरवः विद्रे प्रियस्य मारुतस्य धाम्नः अवेति ते हेडः उदिति उत्तममित्युत्तमं कयानः चित्रः येति भवत् ऊति सदा वृध इति सदा वृधः सखा कया सजिष्ठया वृदा कः अद्य युङ्क्ते धुरिगाः ऋतस्य स्मीवतः भामिनः दुर्हृणायोनितिदुः हृणायोन् आसन्निशोनित्यासन् इशोन् हृत्स्वस इति हृत्सो असः मयो भोनिति मयः भोन् यः येषां भृत्यां प्रणदत् सः जीवात् अग्ने नयां येति देवानां सं नः भवन्तु वाजे वाज इति वाजे वाजे अप्सित्यपसु अग्ने सधिः तव सः ओषधीः अन्विति रुध्यसे गर्भे सन् जायसे पुनः वृषा सोमद्युमानिति द्युमान् असि वृषा देव वृषव्रत इति वृषव्रतः वृषा धर्माणि दधिषे इमं मे वरुण तत् त्वायामि त्वं नः अग्ने सः त्वं नः अग्ने अपां त्वा ये मन्ने साधयामि अपां त्वा ओत्मन्ने साधयामि अपां त्वा भस्मन्ने साधयामि अपां त्वा ज्योतिषि साधयामि अपां त्वा अयने साधयामि अर्णवे सदने सीधा समुद्रे सदने सीधा सलिले सदने सीधा अपां क्षये सीधा अपां सधिषि सीधा अपां त्वा सदने साधयामि अपां त्वा सधस्थ इति सधस्थे साधयामि अपां त्वा पुरीशे साधयामि अपां त्वा योनो साधयामि अपां त्वा पाथसि साधयामि गायत्री छन्दः द्रष्टुप् छन्दः जगति छन्दः अनुष्टुप् छन्दः पङ्क्तिः छन्दः अयं पुरः भुवः तस्य प्राण इति प्राणः भौवायनः वसन्तः प्राणायनः गायत्री वासन्ती गायत्र्यै गायत्रं गायत्रात् वागुंसरित्युपा अगुंसुः वागुंसोरित्युपा अगुंसोः त्रिवृत इति त्रिवृतः रथन्तरमिति रथं तरं रथं तरादिति रथं तरात् वसिष्ठः ऋषिः प्रजापतिगृहीतयेति प्रजापति गृहीतया त्वया प्राणमिति प्राणं गृह्णामि प्रजाभ्य इति प्रजाभ्यः अयं दक्षिणा विश्वकर्मेति विश्वकर्मा तस्य मनः वैश्वकर्मणमिति वैश्वकर्मणं ग्रीष्मः मानसः दृष्टुक् ग्रैष्मे दृष्टुवः ऐडम् ऐडात् अन्तर्याम इत्यन्तः यामः अन्तर्यामादित्यन्तः यामात् पञ्चदश इति पञ्चदशः पञ्चदशादिति पञ्चदशात् बृहद् बृहतः भरद्वाजः ऋषिः प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया मनः गृह्णामि प्रजाभ्य इति प्रजाभ्यः अयं पश्चात् विश्वव्यचा इति विश्वव्यचः तस्य चक्षुः वैश्वव्यचसमिति वैश्वव्यचसं वर्षाणि चाक्षुषाणि जगति वर्षि जगत्याः ऋक्षमं ऋक्षमात् शुक्रः शुक्रात् सप्तदश इति सप्तदशः सप्तदशादिति सप्तदशात् वैरोपं वैरूपात् विश्वामित्र इति विश्वामित्रः ऋषिः प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया चक्षुः गृह्णामि प्रजाभ्य इति प्रजाभ्यः इदम् उत्तरादित्युत्तरात् सुवः तस्य श्रोत्रं सौवं
शरद श्रौत्री अनुष्टुभित्यनोस्तुभ शारदी अनुष्टुभ इत्यनोस्तुभः स्वारं स्वाराद मंसी मंसिनः एकविगुंस इत्येकविगुंसः एकविगुंसादित्येक विगुंसात् वैराजं वैराजात् जमदग्निः ऋषिः प्रजापति गृहीतयेति प्रजापति गृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्य इति प्रजाभ्यः इयम् उपरि मतिः तस्यै वाक् माति हेमन्तः वात्स्यायनः पंक्तिः हैमन्ती पंक्त्यै निधनवदिति निधनवत् निधनवत इति निधनवतः आग्रयणः आग्रयणात् तृणवत्रयस्त्रिगुंसाविति तृणव त्रयस्त्रिगुंसौ तृणवत्रयस्त्रिगुंसाभ्यामिति तृणव त्रयस्त्रिगुंसाभ्यां शाक्वररैवते इति शाक्वर रैवते शाक्वररैवताभ्यामिति शाक्वर ऐवताभ्यां विश्वकर्मेति विश्वकर्मा ऋषिः प्रजापति गृहीतयेति प्रजापति गृहीतया त्वया वाचं गृह्णामि प्रजाभ्य इति प्रजाभ्यः प्राची दिशां वसन्तः ऋतूनाम् अग्निः देवता ब्रह्म द्रविणं त्रिवर्तते त्रिवर्त सोमः सः वो पंचदश वर्तनिरिति पंचदश वर्तनिः त्र्यभिरिति त्रि अभिः वयः कृतम् अयानां पुरो वात इति पुरः वातः वातः सानगः ऋषिः दक्षिणा दिशां ग्रीष्मः ऋतूनाम् इन्द्रः देवता क्षत्रं द्रविणं पंचदश इति पंचदशः स्तोमः सः वो सप्तदश वर्तनिरिति सप्तदश वर्तनिः द्वितीयवाट् इति द्वितीयवाट् मयः त्रेधा अयानां दक्षिणात् वात इति दक्षिणात् वातः वातः सनातन इति सनातनः ऋषिः प्रतीची दिशा वर्षाः ऋतूनां विश्वे देवाः देवताः पीठे द्रविणं सप्तदश इति सप्तदशः स्तोमः सः वो एकविगुंसवर्तनिरित्येकविगुंस वर्तनिः त्रिवत्स इति त्रिवत्सः वयः द्वापरः अयानां पश्चात् वात इति पश्चात् वातः वातः अहभूनः ऋषिः उदीची दिशां शरद ऋतूनां मित्रावरुणामिति मित्रावरुणो देवता पुष्टं द्रविणम् एकविगुंस इत्येकविगुंसा स्तोमः सः वो तृणववर्तनिरिति तृणव वर्तनिः तुर्यवाड् इति तुर्यवाड् वयः आस्कन्द इत्याह स्कन्दः अयानां उत्तरात् वात इत्युत्तरात् वातः वातः रत्नः ऋषिः ऊर्ध्वा दिशां हेमन्त शिशिरामिति हेमन्त शिशिरौ ऋतूनां बृहस्पतिः देवता वत्सः द्रविणम् तृणवैति त्रिनवः सोमः सः वो त्रयस्त्रिगुंसवर्तनिरिति त्रयस्त्रिगुंस वर्तनिः वष्ठवादिति वष्ठवाद् वयः अभिभूरित्यभिभूः अयानां विश्वग्वात इति विश्वग्वातः वातः सुपर्ण इति सुपर्णः ऋषिः पितरः पितामहाः परे अवरे ते नः पान्तु ते नः अवन्तु अस्मिन् ब्रह्मण् अस्मिन् क्षत्रे अस्याम् आशिषीत्याशिषि अस्यां पुरोधायामिति पुरः धायाम् अस्मिन् कर्मण् अस्यां देवहूत्यामिति देवहूत्याम् श्रेयोपसीय आयत्सम्भोदं भूतं चित्रकेतप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादभग्रस्तपल्नभिदपल्ने रोचनो रोचमान शोभनः शोभमान कल्याणः
ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా ఓరుపు గలదానికి ఒనరు దొరతనము నీరుపు గలదానికి నిండు సిరులు ఓరుపు గలదానికి ఒనరు దొరతనము నీరుపు గలదానికి నిండు సిరులు మీరతో నున్నదానికి మిక్కిలి కీర్తి కలుగు మీరతో నున్నదానికి మిక్కిలి కీర్తి కలుగు హారితనము దానికి పరులెల్లా చుట్టాలే హారితనము దానికి పరులెల్లా చుట్టాలే పరులెల్లా చుట్టాలే పరులెల్లా చుట్టాలే ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా ప్రియము గలదానికి తినగొను సౌఖ్యములు నయము గలదానికి నమ్ము లోకము ప్రియము గలదానికి తినగొను సౌఖ్యములు నయము గలదానికి నమ్ము లోకము దయగలదానికి దైవమైన తోడవును దయగలదానికి దైవమైన తోడవును నియతి కలదానికి నెరవేరు పనులు నియతి కలదానికి నెరవేరు పనులు నెరవేరు పనులు నెరవేరు పనులు ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా
ध्रुवयोनिरिति ध्रुवयोनिः ध्रुवा असि ध्रुवां योनिम् एति सीता साध्या मुख्यस्य केतुं प्रथमं पुरस्ताद् अश्विना अध्वर्यो इति साधयताम् इह वासे दक्षे दक्षपितेति दक्षपिता इह सीता देवत्रेति देवात्रा पृथिवी बृहतीरराणा स्वासस्थेति सो आसस्था तनुवा समिति विशस्वा पिता इव येधि सूनवे येति सुसेवेति सुसेवा अश्विना अध्वर्यो इति साधयताम् इह त्वा कुलायिनी वसुमतीति वसुमती वयोधा इति वयः धाः रयिं नः वर्ध बहुलं सुवीरमिति सुवीरं यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి మకర రాశి కన్నె పాయ పుసటికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయ పుసటికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులా రాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి
రాశి ఆముకొను నొరపుల మెరయు అతివకు వృషభ రాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి కోమల పూచి గురుమోవి కోమలికి